विद्यार्थी मित्रांनो, संस्कृत मध्ये समानार्थी शब्दांची डिक्शनरी आहे. अमरसिंह नावाच्या पंडिताने ती रचली म्हणून त्याचं नाव अमरकोश. चला तर मग काही शब्द आपण पाहूयात. गणेशः विनायकः विघ्नराजः द्वैमातुरः गणाधिपः. सरस्वती ब्राह्मी भारती भाषा गीही वाक् वाणी सरस्वती. पितरौ अम्बा जननी माता तातः जनकः पिता. देवः अमराः निर्जराः देवाः त्रिदशाः विबुधाः सुराः. पाषाणः अश्मा ग्रावा शिलाखण्डः पाषाणः प्रस्तरः उपलः. वृक्षः वृक्षः महीरुहः शाखी विटपी पादपः तरुः. पत्रम् पत्रम् पलाशम् छदनम् दलम् पर्णम् छदः. पुष्पम् सुमनाः पुष्पम् प्रसूनम् कुसुमम् सुमम्. पर्वतः महीध्रः शिखरी क्ष्माभृत् अहार्यधरः पर्वतः. असुरः असुराः दैत्याः दैतेयाः दनुजाः इन्द्रारयः दानवाः. धनं द्रव्यं वित्तं स्थापतेयं रिक्थं रुक्थं धनं वसुः. जलं उदकं जीवनं तोयं पानीयं सलिलं जलं. रात्रिः निशा निशीथिनी रात्रिः त्रियामा क्षणदा क्षपा. नदी तरंगिणी शैवलिनी तटिनी ह्रादिनी धुनी. मित्रं वयस्यः स्निग्धः सवयाः मित्रं सखा सुहृत्. गृहं गृहं गेहं उदवसितं वेश्म सद्म निकेतनं. शीघ्रं सत्वरं चपलं तूर्णं अविलम्बितं आशु. सागरः उदन्वान् उदधिः सिन्धुः सरस्वान् सागरः अर्णवः. खगः खगः विहङ्गः विहगः विहङ्गमः विहायः. विद्वान् धीरः मनीषी ज्ञः प्राज्ञः सङ्ख्यावान् पण्डितः कविः. वनम् अटवी अरण्यं विपिनं गहनं काननं वनम्. मार्जारः ओतुः बिडालः मार्जारः वृषदंशकः आखुभुक्. मनः चित्तं चेतः हृदयं स्वान्तं हृद् मानसं मनः. पवनः समीरः मारुतः मरुत् जगत्प्राणः समीरणः. इन्द्रः इन्द्रः मरुत्वान् मघवा बिडौजाः पाकशासनः. मुखं वक्त्रम् आस्यं वदनं तुण्डम् आननं लपनं मुखम्. हेम स्वर्णं सुवर्णं कनकं हिरण्यं हेम हाटकम्. आभरणम् अलङ्कारः आभरणं परिष्कारः विभूषणम्. गङ्गा गङ्गा विष्णुपदी जह्नुतनया सुरनिम्नगा. केशवः दामोदरः ऋषिकेशः केशवः माधवः स्वभूः. सूर्यः भानुः हंसः सहस्रांशुः तपनः सविता रविः.